षष्ठः सर्गः। सनिकामं विमानेषु निषण्णः कामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः। आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम्। रक्षितं राक्षसैर्घोरैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः। रूप्यकोपहितैश्चित्रैस्तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतम्। गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैः स्यन्दनयायिभिः। सिंहव्याघ्रतनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः। बहुरत्नसमाकीर्णं परार्थ्यासनभाजनं महारथसमावासं महारथमहास्वनं। दृश्यैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः। विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः। मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसम्भ्रादैः समुद्रस्वननिस्वनं। तद्राजगुणसम्पन्नं मुख्यैश्चागरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं। भेरीमृदङ्गाभिरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा। समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महद्वेश्म महारत्नपरिच्छदम्। महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजाश्वरथसङ्कुलं। लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः। गृहाद्गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान्। अथ मेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तदा पुप्लुवे स महाकपिः। महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च। वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः। शुकस्य च महातेजाः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगाम हरियूथपः। जम्बुमालेः सुमालेश्च जगाम हरिसत्तमः। रश्मिकेतोश्च भवनं सूर्यकेतोस्तथैव च। वज्रकायस्य च तथा पुप्लुवे स महाकपिः। धूम्राक्षस्य च सम्पातेर्भवनं मारुतात्मजः। विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च। शुकनासस्य वक्रस्य शठस्य विकटस्य च। ब्रह्मकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य नादिनः। विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च। कराळस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणः क्रमेणैव हनुमान् मारुतात्मजः।
तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिं ददर्श स महाकपिः। सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम्। रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृते क्षणाः। शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य रक्षः पतेर्गृहे। राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चैव हरींश्चापि महाजवान्। कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायामैरावतसमान् युधि। निहन्तॄन् परसैन्यानां गृहे तस्मिन् ददर्श सः। क्षरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघसन्ततिनिर्घोषान् दुर्धर्षान् समरे परैः। सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालपरिच्छन्नास्तरुणादित्यसन्निभाः। ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः। लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि। कामस्य गृहकं रम्यं दिवा गृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने। समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम्। अनेकरत्नसङ्कीर्णं निधिजालं समन्ततः धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव। अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराजाथ तद्वेश्मरश्मिमानिव रश्मिभिः। जाम्बूनदमयान्येन शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूथपः। मध्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसम्बाधं कुबेरभवनं यथा। नूपुराणां च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितम्। प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलम् सुव्यूढकक्ष्यं हनुमान् प्रविवेश महागृहम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षष्ठः सर्गः। सप्तमः सर्गः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालम्। निवेशनानां विविधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः ददर्श वेश्मादृषु चन्द्रशालाः। गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि। तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि। ततो ददर्शोच्छ्रितमेघरूपं मनोहरं काञ्चनचारुरूपं
रक्षोऽधिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं तटिद्भिरम्बोदवदर्च्यमानं हंसप्रवेकैरिव वाह्यमानं श्रियायुतं खे सुकृतां विमानं यथा नगाग्रं बहुधातुचित्रं यथा नभश्चग्रहचन्द्रचित्रं ददर्शयुक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गाः रूप्यप्रवालैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानास्तु गजाः सुहस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरं ततः स तां कपिरभिपत्यपूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितः पतिगुणवेगवर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सुचक्षुषः प्रविचरतो महात्मनः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे सप्तमः सर्गः अष्टमः सर्गः सतस्य मध्ये भवनस्य संस्थितं महद्विमानं मणिवज्रचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः तदप्रमेयाप्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवं गतं वायुपथप्रतिष्ठितं व्यराजतादित्यपथस्य लक्ष्मवत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्हरत्नवत् न ते विशेषानि यताः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपः समाधानपराक्रमार्जितं मनः समाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं
ततस्ततस्तुल्यविशेषदर्शनम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभिताननाः महाशनाव्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचनाः महाजवाभूतगणाः सहस्रशः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे अष्टमः सर्गः। नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णमायतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधं रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिरावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् तन्नक्रमकराकीर्णं तिमिङ्गलझषाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरं याहि वैश्रवणे लक्ष्मीर्याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा ऋद्धिरक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थं वेश्मचान्यत् सुनिर्मितं बहुनिर्यूहसङ्कीर्णं ददर्श पवनात्मजः ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः ईहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरम् कूटागारैः शुभाकारैः सर्वतः समलङ्कृतं ज्वलनार्कप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकं जालवातायनैर्युक्तं काञ्चनैस्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकं विद्रुमेण विचित्रेण मणिभिश्च महाघनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितं चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम् कूटागारैर्वराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारुरोह महाकपिः तत्रस्थः स तदा गन्धं पानभक्ष्यान्नसम्भवं दिव्यं सम्मूर्च्छितं जिघ्रद्रूपवन्तमिवानिलं सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम्
इतयेहीत्युवाचेन तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शुभां रावणस्य मनः कान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविभूषितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां समैर्रुजुभिरत्युच्चैः समन्तात्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्याकुथयास्तीर्णां पृथिवीलक्षणाङ्कया पृथिवीमिव विस्तीर्णां सराष्ट्रगृहमालिनीं नादितां मत्तविहगैर्दिव्यगन्धाधिवासितां परार्ध्यास्तरणोपेतां रक्षोधिपनिषेवितां धूम्रामगरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनस्सह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियःसञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्येयं पुरी भवेत् सिद्धिर्वेयं पराहि स्यादित्यमन्यत मारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानाञ्च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानाञ्च प्रदीप्तेत्यभ्यमन्यत ततोपश्यत्कुथासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेषविभूषितं परिवृत्तेऽर्धरात्रे तु पाननिद्रावशङ्गतं क्रीडित्वोपरतं रात्रौ सुष्वापबलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषणं निःशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षीणि मारुतिः अपश्यत्पद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यत श्रीमानुपपत्यामहाकपिः मेने हि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शारदीव प्रसन्नाद्यौस्ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमांस्ताराभिरभिसंवृतः याश्च्यवन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषितां व्यावृत्तगुरुपीनस्रक्प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रापहृतचेतसः व्यावृत्ततिलकाः काश्चिदुद्भ्रन्तनूपुराः पार्श्वे गलितहाराश्च काश्चित्परमयोषितः मुक्ताहारावृताश्चान्याः काश्चिद्विस्रस्तवाससः
व्याविद्धरशनादामाः किशोर्य इव वाहिताः सुकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्लालता इव महावने चन्द्रांशुकिरणाभाश्च हाराः कासाञ्चिदुत्कटाः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् अपरासाञ्च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाश्चक्रवाकोपशोभिताः आपगा इव तारेजुर्जघनैः पुलिनैरिव किङ्किणीजालसङ्कोशास्ताहैमविपुलाम्बुजाः भावग्राहा यशस्तीराः सुप्ता नद्य इवा बभुः मृदुष्वङ्गेषु कासाञ्चित्कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित्कुण्डलानि शुभार्चिषाम् मुखमारुतसंसर्गान् मन्दं मन्दं सुयोषिताम् शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदननिःश्वासः सिषेवे रावणं तदा रावणाननशङ्काश्च काश्चिद्रावणयोषितः मुखानि स्म सपत्नीनामुपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरन्स्तदा बाहूनुपनिधायान्याः पारिहार्य विभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरात्वङ्कमन्यस्यास्तस्याश्चाप्यपरा भुजौ ऊरुपार्श्वकटीपृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यभुजसूत्रेण स्त्रीमालाग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयम् व्यतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकः शक्य आधातुं भूषणाङ्गाम्बरस्रजाम् रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्तानिमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च याः कन्यास्तस्य कामवशं गताः युद्धकामेन ताः सर्वा रावणेन हृता स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काचित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लब्धा न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजां ताम् न चाकुलीना न च हीनरूपा नादक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा
न चापि कान्तस्य न कामनीया। बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी। इमा यथा राक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः। पुनश्च सोचिन्तयादात्तरूपो ध्रुवं विशिष्टा गुणतो हि सीता। अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 9मः सर्गः। 10मः सर्गः। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं। दान्तकाञ्चनचित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्हास्तरणोपेतैरुपपन्नं महाधनैः। तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितम् ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभम् जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमाला विततं ददर्श परमासनम् वालव्यजनहस्ताभिर्वीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तीर्णमाविकाजिनसंवृतम् दामभिर्वरमाल्यानां समन्तादुपशोभितम् तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं सतटिद्गणम् वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरम् क्रीडित्वोपरतं रात्रौ वराभरणभूषितम् प्रियं राक्षसकन्यानां राक्षसानां सुखावहम् पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत्सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरिक्षतौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्ठा स्वङ्गुलीतललक्षितौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्ध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वदेवदानवराविणौ ददर्श स कपिस्तत्र बाहुशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां च परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिर्वकुलोत्तमसंयुतः
मृष्टान्नरससंयुक्तः पानगन्धपुरस्कृतः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितं मकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितं पाण्डरेणापविद्धेन क्षौमेण क्षतजेक्षणम् महार्हेण सुसंवीतं पीतेनोत्तमवाससा माषाराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानचतुर्दिशम् प्रकाशीकृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चापि ददर्शसु महात्मनः पत्नीः सप्रियभार्यस्य तस्य रक्षः पतेर्गृहे शशिप्रकाशवदनाश्चारुकुण्डलभूषिताः अम्लानमाल्याभरणा ददर्श हरियूथपः नृत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णाददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषिताम् ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानन्तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनीपोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी काचिद्वंशं परिष्वज्य सुप्ता कमललोचना रहः प्रियतमं गृह्य सकामेव च कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्तशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वन्तरस्थेन कक्षगेन कृशोदरी पणवेव सहानिन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्समुपगूह्येव भामिनी काचिदाडम्बरं नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबलामालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगूह्या बला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यशुश्रोणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्य वरस्त्रियः निपीड्य च कुचैः सुप्ता कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्शरूपसम्पन्नामपरां स कपिस्त्रियम्
मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिताम् विभूषयन्तीमिव तत्स्वश्रिया भवनोत्तमम् गौरीं कनकवर्णाभामिष्टामन्तःपुरेश्वरीं कपिर्मण्डोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे दशमः सर्गः। एकादशः सर्गः। अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न भोक्तुं वाप्यलङ्कर्तुं न पानमुपसेवितुं नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं न हि रामसमः कश्चिद्विद्यते त्रिदशेष्वपि अन्येयमिति निश्चित्य पानभूमौ चचारसः क्रीडितेनापराः क्लान्ता गीतेन च तथा पराः नृत्तेन चापराः क्लान्ताः पानविप्रहतास्तथा मुरजेषु मृदङ्गेषु पीठिकासु च संस्थिताः तथा स्तरणमुख्येषु संविष्टाश्चापराः स्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसल्लापशीलेन युक्तगीतार्थभाषिणा देशकालाभियुक्तेन युक्तवाक्याभिधायिना रताभिरतसंसुप्तं ददर्श हरियूथपः तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः सर्वकामैरुपेताञ्च पानभूमिं महात्मनः ददर्श हरिशार्दूलस्तस्य रक्षः पतेर्गृहे मृगाणां महिषाणां च वराहाणां च भागशः तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः रौक्मेषु च विशालेषु भाजनेष्वर्धभक्षितान् ददर्श हरिशार्दूलो मयूरान् कुक्कुटांस्तथा वराहवार्ध्राणसकान् दधिसौवर्चलायुतान् शल्यान् मृगमयूरांश्च हनुमानन्ववैक्षत कृकरान् विविधान् सिद्धांश्च कोरानर्धभक्षितान् महिषानेकशल्यांश्च छागांश्च कृतनिष्ठितान् लेह्यानुच्चावचान् पेयान् भोज्यानि विविधानि च तथाम्ललवणोत्तंसैर्विविधैरागषाढवैः हारनूपुरकेयूरैरपविद्धैर्महाधनैः पानभाजनविक्षिप्तैः फलैश्च विविधैरपि कृतपुष्पोपहाराभूरधिकं पुष्यति श्रियम् तत्र तत्र च विन्यस्तैः सुश्लिष्टैः शयनासनैः पानभूमिर्विना वह्निं प्रदीप्तेवोपलक्ष्यते बहुप्रकारैर्विविधैर्वरसंस्कारसंस्कृतैः मांसैः कुशलसम्पृक्तैः पानभूमिगतैः पृथक् दिव्याः प्रसन्ना विविधाः सुराः कृतसुरा अपि शर्करासवमाध्वीकपुष्पासवफलासवाः वासचूर्णैश्च विविधैर्मृष्टास्तैस्तैः पृथक् पृथक्
सन्तताशुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः हिरण्मयैश्च विविधैर्भाजनैः स्फाटिकैरपि जाम्बूनदमयैश्चान्यैः करकैरभिसंवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठं तदा भूरि कपिस्तत्र ददर्शः सोपश्यच्छातकुम्भानि सीधोर्मणिमयानि च राजतानि च पूर्णानि भाजनानि महाकपिः क्वचिदल्पावशेषाणि क्वचित्पीतानि सर्वशः क्वचिन्नैव प्रपीतानि पानानि सददर्शः क्वचिद्भक्ष्यांश्च विविधान् क्वचित्पानानि भागशः क्वचिदन्नावशेषाणि पश्यन् वै विचचारः क्वचित्प्रभिन्नैः करकैः क्वचिदालोलितैर्घटैः क्वचित्सम्पृक्तमाल्यानि जलानि च फलानि च शयनान्यत्र नारीणां शुभ्राणि बहुधा पुनः परस्परं समाश्लिष्य काश्चित् सुप्तावराङ्गनाः काश्चिच्च वस्त्रमन्यस्याः स्वपन्त्याः परिधाय च आहृत्य चाबलाः सुप्ता निद्राबलपराजिताः तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजम् नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दमिवानिलम् चन्दनस्य च शीतस्य शीधोर्मधुरसस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् स्नानानां चन्दनानां च धूपानां चैव मूर्छितः प्रववौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासान्निद्रावशत्वाच्च मदनेन विमूर्च्छितम् पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि एवं सर्वमशेषेण रावणान्तः पुरं कपिः ददर्श सुमहातेजाः न ददर्श च जानकीम् निरीक्षमाणश्च तदा तास्त्रियः स महाकपिः जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परदारापरिग्रहः तस्य प्रादुरभूच्चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चिद्वैकृत्यमुपजायते मनो हि हेतुः सर्वेषामिन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितम् नान्यत्र हि मया शक्या वैदेही परिमार्गितुम् स्त्रियो हि स्त्रीषु दृश्यन्ते सदा सम्परिमार्गणे यस्य सत्त्वस्य या योनिस्तस्यां तत्परिमार्ग्यते न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुम् तदिदं मार्गितं तावच्छुद्धेन मनसा मया रावणान्तः पुरं सर्वं दृश्यते न तु जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीम् तामपश्यन् कपिस्तत्र पश्यन्श्चान्यापरस्त्रियः अपक्रम्य तदा वीरः प्रध्यातुमुपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः
आपानभूमिमुत्सृज्य तद्विचेतुं प्रचक्रमे। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 11 सर्गः। 12 सर्गः। सतस्य मध्ये भवनस्य मारुतिः लतागृहांश्चित्रगृहान्निशागृहान् जगामसीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनाम्। सचिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य तां। ध्रुवं हि सीतां म्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली। सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती। अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्यपथे परे स्थिता। विरूपरूपा विकृता विवर्चसो महाननादीर्घविरूपदर्शनाः। समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरम्। न मेऽस्ति सुग्रीवसमीपगा गतिः सुतीक्ष्णदण्डो बलवांश्च वानरः। दृष्टमन्तःपुरं सर्वं दृष्टा रावणयोषितः। न सीता दृश्यते साध्वी वृथा जातो मम श्रमः। किं नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः। गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः। अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां। ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने। किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः। गतं पारं समुद्रस्य वानराश्च समागताः। अनिर्वेदः श्रियो मूलमनिर्वेदः परं सुखम्। अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। करोति सफलं जन्तोः कर्म यत्तत्करोति सः। तस्मादनिर्वेदकृतं यत्नं चेष्टेऽहमुत्तमम्। भूयस्तावद्विचेष्यामि देशान् रावणपालितान्। आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च। निष्कुटान्तररथ्याश्च विमानानि च सर्वशः। इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे। भूमिगृहांश्चैत्यगृहान् गृहातिगृहकानपि। उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः। अपावृण्वंश्च द्वाराणि कवाटान्यवघाटयन्। प्रविशन्निष्पतंश्चापि प्रपतन्नुत्पतन्नपि। सर्वमप्यवकाशं स विचचार महाकपिः। चतुरङ्गुळमात्रोऽपि नावकाशः स विद्यते। रावणान्तःपुरे तस्मिन् यङ्कपिर्न जगामसः। प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंश्रयाः। दीर्घिकाः पुष्करिण्यश्च सर्वं तेनावलोकितम्। राक्षस्यो विविधाकारा विरूपा विकृतास्तथा। दृष्टा हनुमता तत्र न तु सा जनकात्मजा। रूपेणा प्रतिमालोके वरा विद्याधरस्त्रियः। दृष्टा हनुमता तत्र न तु राघवनन्दिनी। नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः। दृष्टा हनुमता तत्र न तु सीता सुमध्यमा।
प्रमथ्य राक्षसेन्द्रेण नागकन्याबलाद्धृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यन्स्तां महाबाहुः पश्यन्श्चान्यावरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं वीक्ष्यानिलसुतश्चिन्तां पुनरुपागमत् अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहतचेतनः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः। 13 सर्गः। विमानात्तु सुसंक्रम्य प्राकारं हरियूथपः हनुमान् वेगवानासीद् यथा विद्युद्घनान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीतामब्रवीद्वचनं कपिः भूयिष्ठन् लोडिता लङ्का रामस्य चरता प्रियं न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां पल्वलानि तटाकानि सरांसि सरितस्तथा नद्योऽनूपवनान्ताश्च दुर्गाश्च धरणीधराः लोडिता वसुधा सर्वा न तु पश्यामि जानकीम् इह सम्पातिना सीता रावणस्य निवेशने आख्याता गृध्रराजेन न च पश्यामि तामहम् किं नु सीताथ वैदेही मैथिली जनकात्मजा उपतिष्ठेत विवशा रावणं दुष्टचारिणम् क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिभ्यतो रामबाणानामन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पथि सिद्धनिषेविते मन्ये पतितमार्याया हृदयं प्रेक्ष्य सागरम् रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया उपर्युपरि वा नूनं सागरं क्रमतस्तदा विवेष्टमाना पतिता सागरे जनकात्मजा अहो क्षुद्रेण वानेन रक्षन्ती शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिरसिते क्षणा अदुष्टा दुष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिभेक्षणं रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता हा रामलक्ष्मणेत्येवं हायोध्ये चेति मैथिली विलप्य बहुवैदेही न्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने नूनं लालप्यते सीता पञ्जरस्थे वशारिका जनकस्य सुता सीता रामपत्नी सुमध्यमा कथमुत्पलपत्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रणष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमम् निवेद्यमाने दोषस्यादनिवेदने कथं नु खलु कर्तव्यं विषमं प्रतिभाति मे अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किं भवेदिति मतं भूयो हनुमान् प्रविचारयत् यदि सीतामदृष्ट्वाहं वानरेन्द्रपुरीमितः
गमिष्यामि ततः को मे पुरुषार्थो भविष्यति। ममेदल्लङ्घनं व्यर्थं सागरस्य भविष्यति। प्रवेशश्चैव लङ्कायाः राक्षसानां च दर्शनम्। किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः। किष्किन्धां समनुप्राप्तं तौ वा दशरथात्मजौ। गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियम्। न दृष्टेति मया सीता ततस्त्यक्ष्यति जीवितम्। परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियतापनम्। सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति। तन्तु कृच्छ्रगतं दृष्ट्वा पञ्चत्वगतमानसम्। भृशानुरक्तो मेधावी न भविष्यति लक्ष्मणः। विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति। भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति। पुत्रान् मृतान् समीक्ष्याथ न भविष्यन्ति मातरः। कौसल्या च सुमित्रा च कैकेयी च न संशयः। कृतज्ञः सत्यसन्धश्च सुग्रीवः प्लवगाधिपः। रामं तथागतं दृष्ट्वा ततस्त्यक्ष्यति जीवितम्। दुर्मना व्यथिता दीना निरानन्दा तपस्विनी। पीडिता भर्तृशोकेन रुमात्यक्ष्यति जीवितम्। वालिजेन तु दुःखेन पीडिता शोककर्षिता। पञ्चत्वं च गते राज्ञि तारापि न भविष्यति। माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च। कुमारोऽप्यङ्गदः कस्माद्धारयिष्यति जीवितम्। भर्तृजेन तु दुःखेन ह्यभिभूता वनौकसः। शिरांस्यभिहनिष्यन्ति तलैर्मुष्टिभिरेव च। सान्त्वेनानुप्रदानेन मानेन च यशस्विना। लालिताः कपिराजेन प्राणास्त्यक्ष्यन्ति वानराः। न वनेषु न शैलेषु न निरोधेषु वा पुनः। क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः। सपुत्रदाराः सामात्या भर्तृव्यसनपीडिताः। शैलाग्रेभ्यः पतिष्यन्ति समेषु विषमेषु च। विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा। उपवासमथो शस्त्रं प्रचरिष्यन्ति वानराः। घोरमारोदनं मन्ये गते मयि भविष्यति। इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसाम्। सोऽहन्नैव गमिष्यामि किष्किन्धान्नगरीमितः। न च शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना। मय्यगच्छति चेहस्थे धर्मात्मानौ महारथौ। आशयातौ धरिष्येते वानराश्च मनस्विनः। हस्तादानो मुखादानो नियतो वृक्षमूलिकः। वानप्रस्थो भविष्यामि ह्यदृष्ट्वा जनकात्मजाम्। सागरानुपजे देशे बहुमूलफलोदके। चितां कृत्वा प्रवेक्ष्यामि समिद्धमरणीसुतम्। उपविष्टस्य वा सम्यग्लिङ्गिनीं साधयिष्यतः। शरीरं भक्षयिष्यन्ति वायसाश्वापदानि च। इदं महर्षिभिर्दृष्टं निर्याणमिति मे मतिः। सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानकीम्। सुजातमूला सुभगा कीर्तिमाला यशस्विनी। प्रभग्ना चिररात्रियं मम सीतामपश्यतः। तापसो वा भविष्यामि नियतो वृक्षमूलिकः। नीतः प्रतिगमिष्यामि तामदृष्ट्वासि ते क्षणाम्। यदि तः प्रतिगच्छामि सीतामनधिगम्यताम्।
अंगदः सह तैः सर्वैर्वानरैर्न भविष्यति। विनाशे बहवो दोषा जीवन् भद्राणि पश्यति। तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवितसङ्गमः। एवं बहुविधं दुःखं मनसा धारयन् मुहुः नाध्यगच्छत्तदा पारं शोकस्य कपिकुञ्जरः। रावणं वा वधिष्यामि दशग्रीवं महाबलं। काममस्तु हृता सीता प्रत्याचीर्णं भविष्यति। अथवैनं समुत्क्षिप्य उपर्युपरि सागरम्। रामायोपहरिष्यामि पशुं पशुपतेरिव। इति चिन्तां समापन्नः सीतामनधिगम्यताम्। ध्यानशोकपरीतात्मा चिन्तयामास वानरः। यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं। तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः। सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम्। अपश्यन् राघवो भार्यान् निर्दहेत् सर्ववानरान्। इहैव नियताहारो वत्स्यामि नियतेन्द्रियः। न मत्कृते विनश्येयुः सर्वे ते नरवानराः। अशोकवनिका चेयन् दृश्यते या महाद्रुमा। इमामधिगमिष्यामि न हीयं विचिता मया। वसून् रुद्रांस्तथादित्यान् अश्विनौ मरुतोऽपि च। नमस्कृत्वा गमिष्यामि रक्षसान् शोकवर्धनः। जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं। सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने। सः मुहूर्तमिव ध्यात्वा चिन्तावग्रथितेन्द्रियः। उदतिष्ठन्महातेजा हनुमान् मारुतात्मजः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। सतेभ्यस्तु नमस्कृत्य सुग्रीवाय च मारुतिः। दिशः सर्वाः समालोक्य ह्यशोकवनिकां प्रति। स गत्वा मनसा पूर्वमशोकवनिकान् शुभान्। उत्तरं चिन्तयामास वानरो मारुतात्मजः। ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला। अशोकवनिका पुण्या सर्वसंस्कारसंस्कृता। रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान्। भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै। संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च। सिद्धिं मे संविधास्यन्ति देवाः सर्षिगणास्त्विह। ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे। सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत्। वरुणः पाशहस्तश्च सोमादित्यौ तथैव च। अश्विनौ च महात्मानौ मरुतः शर्व एव च। सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः। दास्यन्ति मम ये चान्ये ह्यदृष्टाः पथि गोचराः। तदुन्नसं पाण्डुरदन्तमव्रणं शुचिस्मितं पद्मपलाशलोचनं। द्रक्ष्ये तदार्यावदनं कदान्वहं प्रसन्नताराधिपतुल्यदर्शनम्। क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा। बलाभिभूता ह्यबला तपस्विनी कथन्नु मे दृष्टिपथेद्य सा भवेत्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 13 सर्गः।
चतुर्दशः सर्गः। समुहूर्तमिव ध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारन्तस्य वेश्मनः स तु संहृष्टसर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान् नागवृक्षांश्च्यूतान् कपिमुखानपि अथाम्रवणसञ्छन्नान् लताशतसमावृतान् ज्यामुक्त इव नाराचः पुप्लुवे वृक्षवाटिकाम् सप्रविश्य विचित्रान्तां विहगैरभिनादिताम् राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृताम् विहगैर्मृगसङ्घैश्च विचित्रान् चित्रकाननाम् उदितादित्यसङ्काशान् ददर्श हनुमान् कपिः वृतान् नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिषेविताम् प्रहृष्टमनुजे काले मृगपक्षिसमाकुले मत्तबर्हिणसङ्घुष्टान् नानाद्विजगणायुताम् मार्गमाणो वरारोहान् राजपुत्रीमनिन्दिताम् सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णः शुशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशः सर्वाः प्रधावन्तं वृक्षषण्डगतं कपिः दृष्ट्वा सर्वाणि भूतानि वसन्त इति मेनिरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णा पृथग्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरवस्तरसाभिप्रकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः हनूमता वेगवता कम्पितास्ते नगोत्तमाः पुष्पपर्णफलान्याशु मुमुचुः पुष्पशालिनः विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रयाद्रुमाः बभूवुरगमाः सर्वे मारुतेनेव निर्धुताः निर्धूतकेशी युवतिर्यथा मृदितवर्णका निष्पीतशुभदन्तोष्ठी नखैर्दन्तैश्च विक्षता तथा लाङ्गूलहस्तैश्च चरणाभ्यां च मर्दिता बभूवाशोकवनिका प्रभग्नवरपादपा महालतानां दामानि व्यथमत्तरसा कपिः यथा प्रावृषिविन्ध्यस्य मेघजालानि मारुतः स तत्र मणिभूमीश्च राजतीश्च मनोरमाः तथा काञ्चनभूमीश्च ददर्श विचरन् कपिः वापीश्च विविधाकाराः पूर्णाः परमवारिणा महार्हैर्मणिसूपानैरुपपन्नास्ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैस्तीरजैरुपशोभितैः फुल्लपद्मोत्पलवनाश्चक्रवाकोपकूजिताः नत्यूहरुतसङ्घुष्टा हंससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरद्भिश्च समन्ततः
अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतघनाः करवीरकृतान्तराः ततोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटङ्कूटैश्च सर्वतः परिवारितं शिलागृहैरवततन्नानावृक्षैः समावृतम् ददर्श हरिशार्दूलो रम्यं जगति पर्वतं ददर्श च नगात्तस्मान्नदीं निपतितां कपिः अङ्कादिवसमुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततोयाञ्च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्या दूरात् स पद्मिन्यो नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमान् दीर्घिकाञ्चापि पूर्णान् शीतेन वारिणा मणिप्रवरसूपानां मुक्तासिकतशोभितां विविधैर्मृगसङ्घैश्च विचित्रान् चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् ये केचित्पादपास्तत्र पुष्पोपगफलोपगाः सच्छत्राः सवितर्दीकाः सर्वे सौवर्णवैदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंशुपामेकां ददर्श हरियूथपः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यद्भूमिभागांश्च गर्तप्रस्रवणानि च सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैर्मारुतेन च वीजिताम् किङ्किणीशतनिर्घोषान् दृष्ट्वा विस्मयमागमत् सपुष्पिताग्रान् रुचिरान् तरुणाङ्कुरपल्लवान् तामारुह्य महाबाहुः शिंशुपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्तान् सम्पतन्तीं यदृच्छया अशोकवनिकाचेयन् दृढन् रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी नूनमेष्यति जानकी सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला नूनमेष्यति जानकी अथवा मृगशावाक्षी वनस्यास्य विचक्षणा वनमेष्यति सार्येह रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यमेष्यते वनचारिणी वनेचराणां सततं नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी नदीं चेमां शुभजलान् सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्यनुरूपेयमशोकवनिका शुभा शुभा या पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता
यदि जीवति सा देवी ताराधिपनिभानन आगमिष्यति सावश्यमिमां शिवजलान् नदीम्। एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णघने निलीनः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 14 सर्गः। 15 सर्गः। सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीन् सर्वान् तामन्ववैक्षत। सन्तानकलताभिश्च पादपैरुपशोभिताम् दिव्यगन्धरसूपेतान् सर्वतः समलङ्कृतान् तान् स नन्दनसङ्काशां मृगपक्षिभिरावृताम् हर्म्यप्रासादसम्बाधां कोकिलाकुलनिस्वनाम् काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभिताम् बह्वासनकुथोपेतां बहुभूमिगृहायुताम् सर्वर्तुकुसुमैर्रम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभाम् प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत। निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशश्चित्रैः पुष्पावतंसकैः आमूलपुष्पनिचितैरशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीम् कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशः प्रभया तेषां प्रदीप्त इव सर्वतः पुन्नागाः सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शातकुम्भनिभाः केचित् केचिदग्निशिखोपमाः नीलाञ्जननिभाः केचित् तत्राशोकाः सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतम् द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं द्वितीयं सागरं यथा सर्वर्तु पुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमम् शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायान्तु तस्यां वानरपुङ्गवः सददर्श विदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरम् प्रवालकृतसोपानं तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षूंषि द्योतमानमिव श्रिया विमलं प्रांशुभावत्वादुल्लिखन्तमिवाम्बरम् ततो मलिनसंवीतान् राक्षसीभिः समावृताम् उपवासकृशान् दीनान् निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् मन्दप्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धान् धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीं व्रीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं
ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशामनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियञ्जनमपश्यन्तीं पश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां श्वगणाभिवृतामिव नीलनागाभयावेण्या जघनङ्गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुखार्हान् दुःखसन्तप्तां व्यसनानामकोविदां तान् समीक्ष्य विशालाक्षीमधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना पूर्णचन्द्राननान् शुभ्रूं चारुवृत्तपयोधरां कुर्वतीं प्रभया देवीं सर्वावितिमिरादिशः तान् नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा इष्टान् सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तान् धूमजालेन शिखामिव विभावसोः तान् स्मृतिमिव सन्दिग्धां वृद्धिं निपतितामिव विहतामिव च श्रद्धामाशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव रामोपरोधव्यथितान् रक्षोहरणकर्षिताम् अबलां मृगशावाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेनाप्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभान्नक्षत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिदिहे बुद्धिर्मुहुः सीतान्निरीक्ष्यतु आम्नायानामयोगेन विद्यां प्रशिथिलामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यथा हीनां वाचमर्थान्तरङ्गतां तान् समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि गात्रशोभीन्यलक्षयत् सुकृतौ कर्णवेष्टौ च श्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्यैवेतानि मन्येऽहन्यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि तान्यहन्नोपलक्षये यान्यस्यानावहीनानि तानीमानि न संशयः पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरीयन्नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च
इदञ्चिरगृहीतत्वाद्वसनं क्लिष्टवत्तरम् तथापि नूनं तद्वर्णं तथा श्रीमद्यथेतरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सती यास्य मनसो न प्रणश्यति इयं सा यत्कृते रामश्चतुर्भिः परितप्यते कारुण्येनानृशंस्येन शोकेन मदनेन च स्त्रीप्रणष्टेति कारुण्यादाश्रितेत्यानृशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपमङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा रूपं तस्येयमसि ते क्षण अस्या देव्या मनस्तस्मिंस्तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदति दुष्करं कुरुते रामो य इमां मत्तकाशिनीं सीतां विना महाबाहुर्मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशशंस च तं प्रभुम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 15 सर्गः।